अस्य श्री रामद्वादशनाम स्तोत्र महामन्त्रस्य निटिलाक्षो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीरामचन्द्रो देवता श्रीरामचन्द्र प्रीत्यर्थे जपे विनियोगः। प्रथमं श्रीधरं विद्यां तृतीयं रघुनायकं तृतीयं रामचन्द्रं च चतुर्थे रावणात्मकं पंचमं लोकपूज्यं च षष्ठं जानकीपतिं सप्तमं वासुदेवं च श्रीरामं चाष्टमं तथा नवमं दुर्वादलश्यामं दशमं लक्ष्मणाग्रजम् एकादशं च गोविन्दं द्वादशं सेतुबन्धनं द्वादशैतानि नामानि या पठे श्रुत्यान्विता अर्धरात्रे त्रयोदश्याम् कुष्ठदारिद्र्यनाशनम् अरण्ये चैव संग्रामे अग्नौ भयनिवारणम् ब्रह्महत्या पुरासुरापाने गोहत्यादिनिवारणम् सप्तवारं पठे नित्यं सर्वारिष्टनिवारणम् ग्रहणे च जले स्थित्वा नदीतीरे विशेषताः अश्वमेधशतं पुण्यं ब्रह्मलोके गमिष्यति इति श्रीस्कन्दपुराणे उत्तरखण्डे श्री उमामहेश्वरसंवादे श्रीरामद्वादशनामस्तोत्रं सम्पूर्णम्। रामचन्द्रार्पणमस्तु रामचन्द्रार्पणमस्तु रामचन्द्रार्पणमस्तु।